ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य त्रयोदशः पाठः। त्रयोदशः अकारान्तः पुल्लिङ्गः त्रयोदश शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। त्रयोदशः विशेषणं, पाठः विशेष्यः। त्रयः च दश च त्रयोदश, त्रयोदशानां पूर्णः त्रयोदशः। 13वां पाठ। अंधानां निरीक्षणम्, अंधानाम् अकारान्तः पुल्लिङ्गः अंधः शब्दः षष्ठी विभक्तिः बहुवचनं। निरीक्षणम् अकारान्तः नपुंसकलिङ्गः निरीक्षणशब्दः प्रथमा विभक्तिः एकवचनं। अंधों का निरीक्षण करना। जन्मान्धानां स्पर्शेन्द्रियं प्रायः सुतीक्ष्णं भवति इति प्रसिद्धम्। जन्मान्धानाम् अकारान्तः पुल्लिङ्गः जन्मान्ध शब्दः षष्ठी विभक्तिः बहुवचनं। स्पर्शेन्द्रियम् अकारान्तः नपुंसकलिङ्गः स्पर्शेन्द्रियशब्दः प्रथमा विभक्तिः एकवचनं। प्रायः अव्ययः। सुतीक्ष्णम् अकारान्तः नपुंसकलिङ्गः सुतीक्ष्णशब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। प्रसिद्धम् अकारान्तः नपुंसकलिङ्गः प्रसिद्धशब्दः प्रथमा विभक्तिः एकवचनं। सुतीक्ष्णं विशेषणं, स्पर्शेन्द्रियं विशेष्यः। जन्मना अंधः जन्मान्धः तेषां जन्मान्धानां। स्पर्शस्य इंद्रियं स्पर्शेन्द्रियं। सुष्ठु तीक्ष्णं सुतीक्ष्णं। जन्म से अंधों का स्पर्शेंद्रिय प्रायः सुतीक्ष्ण होता है, ऐसा प्रसिद्ध है। परिचिताः क्रियाः कुर्वन्ति ते लीलयैव। परिचिताः आकारान्तः स्त्रीलिङ्गः परिचिता शब्दः द्वितीया विभक्तिः बहुवचनं। क्रियाः आकारान्तः स्त्रीलिङ्गः क्रिया शब्दः द्वितीया विभक्तिः बहुवचनं। कुर्वन्ति डुक्रिय करणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं। ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। लीलया आकारान्तः स्त्रीलिङ्गः लीला शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः। परिचिताः विशेषणं, क्रियाः विशेष्यः। वे परिचित क्रियाओं को सरलता से ही करते हैं। विना स्खलनं च गच्छन्ति यष्टि सहायाः स्थानात् स्थानं। विना अव्ययः। स्खलनम् अकारान्तः नपुंसकलिङ्गः स्खलनशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः। गच्छन्ति गम्लृगतौ धातुः लट्लकार प्रथमपुरुषः बहुवचनं। यष्टि सहायाः अकारान्तः पुल्लिङ्गः यष्टि सहाय शब्दः प्रथमा विभक्तिः बहुवचनं। स्थानात् अकारान्तः नपुंसकलिङ्गः स्थानशब्दः पंचमी विभक्तिः एकवचनं। स्थानम् अकारान्तः नपुंसकलिङ्गः स्थानशब्दः द्वितीया विभक्तिः एकवचनं। यष्टिः सहायः यस्य, सह यष्टि सहायः, ते यष्टि सहायाः। लकड़ी की सहायता से वे बिना लड़खड़ाए एक स्थान से दूसरे स्थान को जाते हैं। आगामिनः पुरुषस्य पादाघातं श्रुत्वैव ते तं संविदते। आगामिनः नकारान्तः पुल्लिङ्गः आगामिन् शब्दः षष्ठी विभक्तिः एकवचनं। पुरुषस्य अकारान्तः पुल्लिङ्गः पुरुषशब्दः षष्ठी विभक्तिः एकवचनं। पादाघातम् अकारान्तः पुल्लिङ्गः पादाघातशब्दः द्वितीया विभक्तिः एकवचनं। श्रुत्वा अव्ययः एव अव्ययः। ते सर्वनाम पुल्लिङ्गः तत्शब्दः प्रथमा विभक्तिः बहुवचनं। तं सर्वनाम पुल्लिङ्गः तत्शब्दः द्वितीया विभक्तिः एकवचनं। संविदते संपूर्वक विदज्ञाने धातुः लट्लकार प्रथमपुरुषः बहुवचनं। आगामिनः विशेषणं, पुरुषस्य विशेष्यः। पादस्य आघातः पादाघातः तं पादाघातम्। आते हुए पुरुष के पादाघात को वे सुन करके ही जान लेते हैं। केचित् ग्रामिकाः अंधाः गाः मेषान् वा इतस्ततो नयन्ति परिपालयन्ति च। केचित् अव्ययः। ग्रामिकाः अकारान्तः पुल्लिङ्गः ग्रामिकशब्दः प्रथमा विभक्तिः बहुवचनम्। अंधाः अकारान्तः पुल्लिङ्गः अंध शब्दः प्रथमा विभक्तिः बहुवचनं। गाः
ओकारान्तः स्त्रीलिङ्गः गो शब्दः द्वितीया विभक्तिः बहुवचनं मेषान् अकारान्तः पुल्लिङ्गः मेषशब्दः द्वितीया विभक्तिः बहुवचनं वा अव्ययः इतस्ततः अव्ययः नयन्ति णीये प्रापणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं परिपालयन्ति परिपूर्वक पालरक्षणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं च अव्ययः केचित् विशेषणं केचित् ग्रामिकाः विशेषणे अन्धाः विशेष्यः। कुछ गांव में रहने वाले अंधे गायों को और भेड़ों को इधर उधर ले जाते हैं और पालते हैं। अपरे नित्याभ्यासेन अनुतिष्ठन्ति शौचिकस्यापि व्यापारम्। अपरे सर्वनाम पुल्लिंग अपर शब्दः प्रथमा विभक्तिः बहुवचनं नित्याभ्यासेन अकारान्तः पुल्लिंगः नित्याभ्यास शब्दः तृतीया विभक्तिः एकवचनं अनुतिष्ठन्ति अनुपूर्वक स्थागतनिवृत्तौ धातुः लट्लकार प्रथमपुरुषः बहुवचनं शौचिकस्य अकारान्तः पुल्लिंगः शौचिक शब्दः षष्ठी विभक्तिः एकवचनम् अपि अव्ययः व्यापारम् अकारान्तः पुल्लिंगः व्यापार शब्दः द्वितीया विभक्तिः एकवचनं नित्यम् अभ्यासः नित्याभ्यासः तेन नित्याभ्यासेन शौच्या जीवति इति शौचिकः तस्य शौचिकस्य। दूसरे प्रतिदिन अभ्यास के द्वारा दर्जी का भी व्यापार करते हैं। अतः कस्मिंश्चित् ग्रामे निवसन्ति स्म षडन्धाः। अथ अव्ययः कस्मिंश्चित् अव्ययः ग्रामे अकारान्तः पुल्लिङ्गः ग्रामशब्दः सप्तमी विभक्तिः एकवचनं निवसन्ति निपूर्वक वस निवासी धातुः लट्लकार प्रथमपुरुषः बहुवचनं स्म अव्ययः षट् संख्यावाची षट् शब्दः प्रथमा विभक्तिः बहुवचनम् अन्धाः अकारान्तः पुल्लिङ्गः अन्धशब्दः प्रथमा विभक्तिः बहुवचनं कस्मिंश्चित् विशेषणं ग्रामे विशेष्यः षट् विशेषणम् अन्धाः विशेष्यः। किसी गांव में 6 अंधे रहते थे। आत्मनः स्पर्शज्ञाने प्रावीण्यमुद्दिश्य संजाताः कदाचित् तेषाम् अहमहमिका। आत्मनः नकारान्तः पुल्लिङ्गः आत्मन् शब्दः षष्ठी विभक्तिः एकवचनं स्पर्शज्ञाने अकारान्तः नपुंसकलिङ्गः स्पर्शज्ञानशब्दः सप्तमी विभक्तिः एकवचनं प्रावीण्यम् अकारान्तः नपुंसकलिङ्गः प्रावीण्यशब्दः द्वितीया विभक्तिः एकवचनम् उद्दिश्य अव्ययः संजाताः अकारान्तः पुल्लिङ्गः संजातशब्दः प्रथमा विभक्तिः बहुवचनं कदाचित् अव्ययः तेषां सर्वनाम पुल्लिङ्गः तत् शब्दः षष्ठी विभक्तिः एकवचनम् अहमहमिका आकारान्तः स्त्रीलिङ्गः अहमहमिका शब्दः प्रथमा विभक्तिः एकवचनं संजाता विशेषणम् अहमहमिका विशेष्यः। स्पर्शस्य ज्ञानं स्पर्शज्ञानं तस्मिन् स्पर्शज्ञाने अहमहं शब्दो अस्ति अत्र इति अहमहमिका। अपने स्पर्श ज्ञान में निपुणता को उद्देशित करके किसी समय उनकी मयमय हुई। ततस्तैरेव प्रतिज्ञातं ततः अव्ययः तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनम् एवं अव्ययः प्रतिज्ञातम् अकारान्तः नपुंसकलिंग प्रतिज्ञात शब्दः प्रथमा विभक्तिः एकवचनम्। उसके बाद उनके द्वारा ऐसी प्रतिज्ञा की गई। गजस्य आकारं यः कोऽपि यथार्थं वर्णयति स एव अस्मासु श्रेष्ठ इति। गजस्य अकारान्तः पुल्लिङ्गः गज शब्दः षष्ठी विभक्तिः एकवचनम् आकारम् अकारान्तः पुल्लिङ्गः आकार शब्दः द्वितीया विभक्तिः एकवचनं यः सर्वनाम पुल्लिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः यथार्थम् अव्ययः वर्णयति वर्णवर्णनित्य के धातुः लट्लकार प्रथम पुरुषः एकवचनं स अव्यय सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः अस्मासु सर्वनाम अस्मत् शब्दः सप्तमी विभक्तिः बहुवचनं श्रेष्ठः अकारान्तः पुल्लिङ्गः श्रेष्ठ शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। सः विशेषणं श्रेष्ठः विशेष्यः अर्थमनतिक्रम्य यथार्थम्।
गजति मदेन मत्तो भवति इति गजः। हाथी के आकार को जो कोई भी यथार्थतया वर्णन करता है वह ही हम में श्रेष्ठ है, ऐसा। स्पर्शमात्रेण एव असौ हस्ती वर्णनीयः। स्पर्शमात्रेण अकारान्तः पुल्लिङ्गः स्पर्शमात्रशब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः असौ। सर्वनामपुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं हस्ती नकारान्तः पुल्लिङ्गः हस्तिन् शब्दः प्रथमा विभक्तिः एकवचनं वर्णनीयः अकारान्तः पुल्लिङ्गः वर्णनीय शब्दः प्रथमा विभक्तिः एकवचनम्। असौ वर्णनीयः विशेषणे हस्ती विशेष्यः। छूने मात्र से ही यह हाथी है ऐसा वर्णन किया जाना चाहिए। न कस्याप्यन्यस्य साहाय्यं ग्रहीतव्यमिति। न अव्ययः कस्य। सर्वनाम पुल्लिंग किं शब्दः षष्ठी विभक्तिः एकवचनम् अपि अव्ययः अन्यस्य। सर्वनाम पुल्लिंग अन्यत् शब्दः षष्ठी विभक्तिः एकवचनं साहाय्यम्। अकारान्तः नपुंसकलिंग साहाय्य शब्दः प्रथमा विभक्तिः एकवचनं ग्रहीतव्यम्। अकारान्तः नपुंसकलिंग ग्रहीतव्य शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। और किसी की भी सहायता नहीं लिया जाना चाहिए। तदनुरोधात् ते अंधाः प्राप्ताः गजस्य समीपम्। तदनुरोधात् अकारान्तः पुल्लिङ्गः तदनुरोध शब्दः पंचमी विभक्तिः एकवचनं ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनम्। अंधाः अकारान्तः पुल्लिङ्गः अंधशब्दः प्रथमा विभक्तिः बहुवचनं। प्राप्ताः अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः बहुवचनं। गजस्य अकारान्तः पुल्लिङ्गः गज शब्दः षष्ठी विभक्तिः एकवचनं। समीपम् अकारान्तः नपुंसकलिङ्गः समीप शब्दः द्वितीया विभक्तिः एकवचनं। ते विशेषणम् अंधाः विशेष्यः प्राप्ताः विशेषणम्। उस अनुरोध से वे अंधे हाथी के समीप प्राप्त हुए। प्रथमो यावदुपसर्पति तावत् कर्ण उदरं सोऽस्पृशत्। प्रथमः अकारान्तः पुल्लिङ्गः प्रथमशब्दः प्रथमा विभक्तिः एकवचनं। यावत् अव्ययः उपसर्पति उपपूर्वक सृप्लृ गतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। तावत् अव्ययः कर्णः नकारान्तः पुल्लिङ्गः कर्ण शब्दः षष्ठी विभक्तिः एकवचनम्। उदरम् अकारान्तः नपुंसकलिङ्ग उदर शब्दः द्वितीया विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्ति एकवचनम्। अस्पृशत् स्पृश संस्पर्शने धातुः लङ्लकार प्रथम पुरुषः एकवचनम्। पहला जैसे ही पास जाता है वैसे ही हाथी के पेट को छूया। ततः स उच्चैरवदत् ततः अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम्। उच्चैः अव्ययः अवदत् वद व्यक्तायां वाचे धातुः लङ्लकार प्रथम पुरुषः एकवचनम्। उसके बाद वह ऊंचा बोला अहो भित्तिरेवेषा दृश्यते। अहो अव्ययः भित्तिः इकारान्तः स्त्रीलिङ्गः भित्तिशब्दः प्रथमा विभक्तिः एकवचनम्। एव अव्ययः एषा सर्वनाम स्त्रीलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं। दृश्यते दृश्यप्रेक्षणे धातुः लट्लकार प्रथम पुरुषः एकवचनम्। एषा विशेषणं भित्तिः विशेष्यः। यह दीवार जैसी ही दिखती है। भित्तिरूपो ननु गजः इति। भित्तिरूपः अकारान्तः पुल्लिङ्गः भित्तिरूप शब्दः प्रथमा विभक्तिः एकवचनं। ननु अव्ययः गजः अकारान्तः पुल्लिङ्गः गज शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। भित्तिरूपः विशेषणं गजः विशेष्यः। भित्तेः रूपमिव रूपं यस्य सः भित्तिरूपः। निश्चय से हाथी दीवार के समान है, ऐसा। द्वितीयेन धृतस्तस्य पशोः पादः। उक्तं च द्वितीयेन अकारान्तः पुल्लिङ्गः द्वितीय शब्दः तृतीया विभक्तिः एकवचनं। धृतः अकारान्तः पुल्लिङ्गः धृतशब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। पशोः उकारान्तः पुल्लिङ्गः पशुशब्दः षष्ठी विभक्तिः एकवचनं। पादः अकारान्तः पुल्लिङ्गः पादशब्दः प्रथमा विभक्तिः एकवचनं। दूसरे के द्वारा
उस पशु का पैर पकड़ा गया और बोला गया। अहो स्थूलता अस्य स्तंभस्य। अहो अव्ययः, स्थूलता आकारान्तः स्त्रीलिङ्गः, स्थूलता शब्दः प्रथमा विभक्तिः एकवचनम्, अस्य सर्वनाम पुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं, स्तंभस्य अकारान्तः पुल्लिङ्गः, स्तंभशब्दः षष्ठी विभक्तिः एकवचनम्, अस्य विशेषणं स्तंभस्य विशेष्यः। ओहो इस खंभे की स्थूलता। स्तंभरूपः खलु गजः। स्तंभरूपः अकारान्तः पुल्लिङ्गः, स्तंभरूपशब्दः प्रथमा विभक्तिः एकवचनं, खलु अव्ययः, गजः अकारान्तः पुल्लिङ्गः, गजशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। स्तंभरूपः विशेषणं, गजः विशेष्यः। स्तंभस्य रूपमेव रूपं यस्य सः स्तंभरूपः। ओहो हाथी खंबे के रूप वाला है, ऐसा। तृतीयेन करे प्राप्तं हस्तिनो लाङ्गूलं। तृतीयेन अकारान्तः पुल्लिङ्गः, तृतीयशब्दः तृतीया विभक्तिः एकवचनं, करे अकारान्तः पुल्लिङ्गः, करशब्दः सप्तमी विभक्तिः एकवचनं, प्राप्तम् अकारान्तः नपुंसकलिङ्गः, प्राप्तशब्दः प्रथमा विभक्तिः एकवचनं, हस्तिनः नकारान्तः पुल्लिङ्गः, हस्तिनशब्दः षष्ठी विभक्तिः एकवचनं, लाङ्गूलम् अकारान्तः नपुंसकलिङ्गः, लाङ्गूलशब्दः प्रथमा विभक्तिः एकवचनं, प्राप्तं विशेषणं, लाङ्गूलं विशेष्यः। तीसरे के द्वारा हाथी का पूंछ पकड़ा गया। तदा असौ उदगिरत्। तदा अव्ययः असौ, सर्वनाम पुल्लिङ्ग, अदस् शब्दः प्रथमा विभक्तिः एकवचनम्, उदगिरत् उत्पूर्वक, ग्री शब्दे धातुः, लङ्लकार प्रथमपुरुषः एकवचनं। तब वह बोला, आश्चर्यं भोः रज्जुरेव इयम् इति मन्ये। आश्चर्यम् अकारान्तः नपुंसकलिङ्ग, आश्चर्यशब्दः प्रथमा विभक्तिः एकवचनं, भो अव्ययः, रज्जुः उकारान्तः स्त्रीलिङ्गः, रज्जुशब्दः प्रथमा विभक्तिः एकवचनं, एव अव्ययः, अयम् इयं सर्वनाम स्त्रीलिङ्ग, इदं शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः, मन्ये मनज्ञाने धातुः, लट् लकार उत्तमपुरुषः एकवचनम्। आश्चर्य है, यह रस्सी ही है, ऐसा मानता हूँ। असंशयं रज्जुरूपोऽयं कुञ्जर इति। असंशयम् अकारान्तः नपुंसकलिङ्ग, असंशयशब्दः प्रथमा विभक्तिः एकवचनं, रज्जुरूपः अकारान्तः पुल्लिङ्गः, रज्जुरूपशब्दः प्रथमा विभक्तिः एकवचनम्, अयं सर्वनाम पुल्लिङ्ग, इदं शब्दः प्रथमा विभक्तिः एकवचनं, कुञ्जरः अकारान्तः पुल्लिङ्गः, कुञ्जरशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। न संशयम् असंशयम्, रज्जुरूपः अयं विशेषणे, कुञ्जरः विशेष्यः। रज्जोः रूपमेव रूपं यस्य सः रज्जुरूपः। संशय नहीं, यह हाथी रस्सी के रूप के समान है, रस्सी के रूप वाला है। चतुर्थो हस्तेन गृहीतवान् नागस्य कर्णम्। चतुर्थः अकारान्तः पुल्लिङ्गः, चतुर्थशब्दः प्रथमा विभक्तिः एकवचनं, हस्तेन अकारान्तः पुल्लिङ्गः, हस्तशब्दः तृतीया विभक्तिः एकवचनं, गृहीतवान् तकारान्तः पुल्लिङ्गः, गृहीतवत् शब्दः प्रथमा विभक्तिः एकवचनं, नागस्य अकारान्तः पुल्लिङ्गः, नागशब्दः षष्ठी विभक्तिः एकवचनं, कर्णम् अकारान्तः पुल्लिङ्गः, कर्णशब्दः द्वितीया विभक्तिः एकवचनं। चौथा हाथ से हाथी का कान पकड़ा। ससंभ्रमं तेनोद्घोषितं। ससंभ्रमम् अव्ययः, तेन सर्वनाम पुल्लिङ्ग, तत् शब्दः तृतीया विभक्तिः एकवचनम्, उद्घोषितम् अकारान्तः नपुंसकलिङ्ग, उद्घोषितशब्दः प्रथमा विभक्तिः एकवचनं। संभ्रमेण सह ससंभ्रमम्। हड़बड़ाते हुए उसके द्वारा बोला गया। हन्त विस्तृतम् एतद् व्यजनं। हन्त अव्ययः, विस्तृतम्
अकारान्तः नपुंसकलिङ्ग विस्तृतशब्दः प्रथमा विभक्तिः एकवचनम् एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं व्यजनम् अकारान्तः नपुंसकलिङ्ग व्यजनशब्दः प्रथमा विभक्तिः एकवचनं विस्तृतम् एतद् विशेषणे व्यजनं विशेष्यः। ओहो यह पंखा चौड़ा है। व्यजनरूपोऽयं मातङ्ग इति मे निश्चयः इति। व्यजनरूपः अकारान्तः पुल्लिङ्गः व्यजनरूपशब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं मातङ्गः अकारान्तः पुल्लिङ्गः मातङ्गशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं निश्चयः अकारान्तः पुल्लिङ्गः निश्चयशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। व्यजनरूपः अयं विशेषणे मातङ्गः विशेष्यः। व्यजनस्य रूपमेव रूपं यस्य सः व्यजनरूपः। यह हाथी पंखे के रूप वाला है ऐसा मेरा निश्चय है। पंचमो गजस्य शुण्डाम् अवलम्ब्य प्राख्यापयत् दीर्घस्वरेण। पंचमः अकारान्तः पुल्लिङ्गः पंचमशब्दः प्रथमा विभक्तिः एकवचनं गजस्य अकारान्तः पुल्लिङ्गः गजशब्दः षष्ठी विभक्तिः एकवचनं शुण्डाम् आकारान्तः स्त्रीलिङ्गः शुण्डाशब्दः द्वितीया विभक्तिः एकवचनम् अवलम्ब्य अव्ययः प्राख्यापयत् प्रपूर्वक ख्यापि धातुः लङ्लकार प्रथमपुरुषः एकवचनं दीर्घस्वरेण अकारान्तः पुल्लिङ्गः दीर्घस्वरशब्दः तृतीया विभक्तिः एकवचनं। दीर्घः स्वरः दीर्घस्वरः तेन दीर्घस्वरेण। पांचवा हाथी के सूंड पर लटक कर लंबे स्वर से बोला अये विशालोऽसौ सर्पोत्र विलुठति। अये अव्ययः विशालः अकारान्तः पुल्लिङ्गः विशालशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं सर्पः अकारान्तः पुल्लिङ्गः सर्पशब्दः प्रथमा विभक्तिः एकवचनम् अत्र अव्ययः विलुठति विपूर्वक लुठविलोडने धातुः लट्लकार प्रथमपुरुषः एकवचनं। विशालः असौ विशेषणे सर्पः विशेष्यः। ओहो यह विशाल सर्प यहाँ लटक रहा है। अहि रूपोऽसौ करीति मे मतिः इति। अहि रूपः अकारान्तः पुल्लिङ्गः अहि रूपशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं करी नकारान्तः पुल्लिङ्गः करिशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं मतिः इकारान्तः स्त्रीलिङ्गः मतिशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। अहिरूपः असौ विशेषणे करी विशेष्यः। वह सांप के रूप के समान है। वह हाथी सांप के रूप के समान है ऐसा मेरा मानना है। अंततः षष्ठोऽन्धस्तस्य वारणस्य रथं धृतवान् उच्चैरवदच्च। अंततः अव्ययः षष्ठः अकारान्तः पुल्लिङ्गः षष्ठशब्दः प्रथमा विभक्तिः एकवचनम् अन्धः अकारान्तः पुल्लिङ्गः अन्धशब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं वारणस्य अकारान्तः पुल्लिङ्गः वारणशब्दः षष्ठी विभक्तिः एकवचनं रथम् अकारान्तः पुल्लिङ्गः रथशब्दः द्वितीया विभक्तिः एकवचनं धृतवान् तकारान्तः पुल्लिङ्गः धृतवत् शब्दः प्रथमा विभक्तिः एकवचनम् उच्चैः अव्ययः अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः। षष्ठः विशेषणम् अन्धः विशेष्यः तस्य विशेषणं वारणस्य विशेष्यः। अंत में छठा अंधा उस हाथी के दांत को पकड़ा और ऊंचा बोला अहो निशितः कठिनश्चायं शूलः। अहो अव्ययः निशितः अकारान्तः पुल्लिङ्गः निशितशब्दः प्रथमा विभक्तिः एकवचनं कठिनः अकारान्तः पुल्लिङ्गः कठिनशब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं शूलः अकारान्तः पुल्लिङ्गः शूलशब्दः प्रथमा विभक्तिः एकवचनं निशितः कठिनः अयं विशेषणानि शूलः विशेष्यः। ओहो यह भाला नुकीला और कठोर है।
शूलरूप एष द्विरद इति नात्र संशयः इति। शूलरूपः अकारान्तः पुल्लिङ्गः, शूलरूपशब्दः प्रथमाविभक्तिः एकवचनम्, एषः सर्वनामपुल्लिङ्ग, एतत् शब्दः प्रथमाविभक्तिः एकवचनं, द्विरदः अकारान्तः पुल्लिङ्गः, द्विरदशब्दः प्रथमाविभक्तिः एकवचनम् इति अव्ययः, न अव्ययः, अत्र अव्ययः, संशयः अकारान्तः पुल्लिङ्गः, संशयशब्दः प्रथमाविभक्तिः एकवचनम् इति अव्ययः। शूलस्य रूपमेव रूपं यस्य सः शूलरूपः। शूलरूपः एषः विशेषणे, द्विरदः विशेष्यः। द्वौ रदौ यस्य सः द्विरदः। यह हाथी भाले के रूप के समान है, ऐसा संशय नहीं। अनन्तरं ते सर्वे व्याचक्षत स्वमतं तारस्वरेण न चामन्यन्त परमतम्। अनन्तरम् अव्ययः, ते सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमाविभक्तिः बहुवचनं, सर्वे सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमाविभक्तिः बहुवचनं, व्याचक्षत वि आङ् पूर्वक चक्षिङ् व्यक्तायां वाचि धातुः, लङ् लकार प्रथमपुरुषः बहुवचनं, स्वमतम् अकारान्तः नपुंसकलिङ्गः, स्वमतशब्दः द्वितीया विभक्तिः एकवचनं, तारस्वरेण अकारान्तः पुल्लिङ्गः, तारस्वरशब्दः तृतीया विभक्तिः एकवचनं, न अव्ययः च अव्ययः, अमन्यन्त मनज्ञाने धातुः, लङ् लकार प्रथमपुरुषः बहुवचनं, परमतम् अकारान्तः नपुंसकलिङ्ग, परमतशब्दः द्वितीया विभक्तिः एकवचनं। बाद में वे सभी अपने मत को ऊंचे स्वर से बोले और एक दूसरे के मत को नहीं माना। तेन सुचिरं प्रावर्तत तेषां महान् विवादः। तेन सर्वनाम नपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं, सुचिरम् अव्ययः, प्रावर्तत प्रपूर्वक वृत्तुवर्तने धातुः, लङ् लकार प्रथमपुरुषः एकवचनं, तेषां सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं, महान् तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमाविभक्तिः एकवचनं, विवादः अकारान्तः पुल्लिङ्गः विवादशब्दः प्रथमाविभक्तिः एकवचनं। महान विशेषणं, विवादः विशेष्यः। उससे उनका महान विवाद बहुत समय तक चला। एवं अपूर्वं किमपि तेषां निरीक्षणकौशलं ज्ञात्वा भृशं विनोदमन्वभवन् सर्वे ग्रामवासिनो जनाः। एवं अव्ययः, अपूर्वम् अकारान्तः नपुंसकलिङ्ग, अपूर्वशब्दः द्वितीया विभक्तिः एकवचनं, किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः एकवचनम्, अपि अव्ययः, तेषां सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं, निरीक्षणकौशलम् अकारान्तः नपुंसकलिङ्ग, निरीक्षणकौशलशब्दः द्वितीया विभक्तिः एकवचनं, ज्ञात्वा अव्ययः, भृशम् अव्ययः, विनोदम् अकारान्तः पुल्लिङ्गः विनोदशब्दः द्वितीया विभक्तिः एकवचनम्, अन्वभवन् अनुपूर्वक भूसत्तायां धातुः, लङ् लकार प्रथमपुरुषः बहुवचनं, सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमाविभक्तिः बहुवचनं, ग्रामवासिनः नकारान्तः पुल्लिङ्गः ग्रामवासिन शब्दः प्रथमाविभक्तिः बहुवचनं, जनाः अकारान्तः पुल्लिङ्गः जन शब्दः प्रथमाविभक्तिः बहुवचनम्। अपूर्वं किं विशेषणे, निरीक्षणकौशलं विशेष्यः। सर्वे ग्रामवासिनः विशेषणे, जनाः विशेष्यः। निरीक्षणस्य कौशलं, निरीक्षणकौशलं तत् निरीक्षणकौशलं। ग्रामे वसितुं शीलमस्य इति ग्रामवासी, ते ग्रामवासिनः। ऐसे किसी उनके अपूर्व निरीक्षण कौशल को जानकर सारे ग्रामवासी लोग बहुत विनोद को अनुभव किए। इति त्रयोदशः पाठः।